नमस्काराः सुहृदः सिद्धान्तकौमुद्याः चत्वारिंशदधिकशततमे पाठे अद्य सर्वेषां श्रोतॄणां हार्दिकं स्वागतम् अस्ति। बहुसमयादनन्तरम् अद्य पाठः प्रारभ्यते। विगते 39 पाठे घस्लि अदने इति धातुः प्रारब्ध एव आसीत्। अतः तस्मादेव धातोः आरभ्य अद्य पाठः प्रारभ्यते। अदने भक्षणे अर्थे लृदित् घस धातुः वर्तते। अयं धातुः सर्वत्र न प्रयुज्यते। सर्वत्र प्रयोगाभावे लिंगम अस्ति। अदादिगणे पठितो यो धातुः अदधातुः तस्य स्थाने लिटि लकारे लिट्यन्यतरस्याम् इति सूत्रेण विकल्पेन घस्लादेशः। यदि अयं धातुः सार्वत्रिकः स्यात् तर्हि अदधातोः लिटि विकल्पेन घस्लादेश विधानं व्यर्थं स्यात्। अस्य धातोः लिटि जघास इत्यादि रूप सिद्धौ, अदधातोश्च लिटि आद इत्यादि रूप सिद्धौ। रूपद्वय सिद्धौ जातायां विकल्पेन लिटि घस्लादेश विधानं किमर्थम् इति प्रश्नः स्यात्। अतः लिट्यन्यतरस्याम् इति लिंगेन अयं धातुः सर्वत्र न प्रयुज्यते, किन्तु तत्रैव प्रयुज्यते यत्र प्रयोगे किमपि लिंगम अस्ति अथवा किमपि वचनम अस्ति। यथा सार्वधातुकेषु लकारेषु शब्द विषये अस्य प्रयोगो भवति। तत्र प्रमाणं किं? अत्रैव भ्वादि प्रकरणे पाठः परस्मैपदिषु धातुषु पाठः लिंगं वर्तते यत् अस्य धातोः शब्द विषये परस्मैपदे प्रयोगो भवति इति उक्तं ग्रंथकारेण। अत्रैव पाठः शपि परस्मैपदे लिंगम। लृदित करणम अंगि घस्लि धातुः लृदित कृतः। लृदित्वस्य फलं किमस्ति? पुषादि द्युताद्य लृदितः परस्मैपदेषु इति सूत्रेण लुङि लकारे चलेः स्थाने सेजादेशं बाधित्वा हंगादेशः। अतः तेन अस्य प्रयोगः लुङि लकारे भवति लृदित्वात्। किंच अनिट्कारिकासु अस्य धातोः पाठो वर्तते श्लिष्यतयो घसिः इति रूपेण। तेन ज्ञायते यद् अस्य धातोः प्रयोगः वलाद्यार्थ धातु प्रत्यय विषये भवति। लुटि तास् विषये, लृटि लृङि च स्यो विषये, एवमेव अन्येषु बलादिषु कृत्सु प्रत्ययेषु अपि। अतएव उक्तम अनिट्कारिकासु पाठो वलाद्यार्थ धातुके लिंगम ज्ञापकम इति योजनीयम्। कुमरचि तु विशिष्योपादानम् श्री घस्यदः कुमरच इति सूत्रे घस धातोः उपादानम् अस्ति। अतः तेन सूत्रेण घस धातोः कुमरच इति प्रत्ययो भवति। एवं च यत्र यत्र लिंगम वचनं वा प्रमाणम् अस्ति तत्र तत्र अस्य घस धातोः प्रयोगो भवति। लटि शब्द विषये प्रयोगो भवति। अतः लटि रूपाणि भवन्ति घसति घसतः घसन्ति, घससि घसतः घसत, घसामि घसावः घसामः।
लिटि प्रयोगे किमपि लिंगम वचनं वा नास्ति, अतः अस्य धातोः लिटि प्रयोगो न भवति, किंतु अधः स्थाने यह घसादेशो भवति विकल्पेन तस्य प्रयोगो भवति। लुटि प्रयोगो भवति, तत्र बलादिः आर्धातुक प्रत्ययः वर्तते तास्, तस्य तासः प्राप्तस्य इडागमस्य निषेधो भविष्यति, एकाच उपदेशेन उदात्तात् इति सूत्रेण। अतः लुटि रूपाणि भवन्ति घस्ता घस्तारौ घस्तारः, घस्तासि घस्तास्थः घस्तास्थ, घस्तास्मि घस्तास्वः घस्तास्मा। लिटि बलादिः आर्धातुकः वर्तते स्यः, तस्य प्राप्तस्य इडागमस्य एकाच उपदेशेन उदात्तात् इति निषेधो भवति। रूपं भवति घस् स्य ति, तत्र स्य इति सकारादौ आर्धातुके प्रत्यये परतः धातोः सकारस्य तकारादेश विधानार्थं सूत्रम् उपस्थाप्यते। सूत्रमस्ति सः स्यार्ध धातुके। अत्र सूत्रे त्रीणि पदानि वर्तन्ते। सः इति स इति प्रातिपदिकस्य षष्ठ्येक वचने रूपम्, सि स इत्यस्य सप्तम्येक वचने रूपम्, आर्ध धातुके सप्तम्येक वचने रूपम्। आर्ध धातुके इत्यस्य विशेषणं वर्तते सि इति सप्तम्यन्तं वर्णवाचकं पदम्, अतः तदन्त विधिं बाधित्वा तदादि विधिर्भवति, यस्मिन् विधिस्तदादा वल्ग्रहणे इति परिभाषया। तेन सी आर्ध धातुके इत्यस्य इत्यनयोः पदयोः अर्थो भवति सादौ सकारादौ आर्ध धातुके प्रत्यये परतः। तर्हि किं भवति सकारादौ आर्ध धातुके प्रत्यये परतः? उच्यते सः सकारस्य स्थाने। सकारस्य स्थाने कः भवति? तः। अच उपसर्गात् तः इति सूत्रात् तः इत्यस्य अनुवृत्त्या। तत्र तः इति अकारः उच्चारणार्थः, तः अर्थात् तकारः व्यञ्जनमात्रं। सकारस्य व्यञ्जनस्य स्थाने तकारः व्यञ्जनम् आदेशो भवति। सकारस्य स्थाने तकारः आदेशो भवति सकारादौ आर्ध धातुके प्रत्यये परतः इति सूत्रस्य अर्थः निष्पन्नः। अत्र घस् इति यः सकारः, तस्य सकारस्य स्थाने अनेन सूत्रेण तकारः आदेशो भवति, यतो हि सकारादि आर्धातुकः प्रत्ययः परः अस्ति स्यः। सकारस्य स्थाने तकारादेशे कृते रूपं जातं घत्स्यति। एवमेव अन्यानि रूपाणि घत्स्यतः घत्स्यन्ति, घत्स्यसि घत्स्यथः घत्स्यथ, घत्स्यामि घत्स्यावः घत्स्यामः। सः स्यार्ध धातुके सस्यतः स्यात् साधु आर्ध धातुके घत्स्यति विजातम्। अग्रे लुटि लकारे यथा लटि तद्वत् घसतु घसतात् घसतां घसन्तु, घस घसतात् घसतं घसत, घसानि घसाव घसाम। अग्रे लङि अघसत् अघसताम् अघसन्, अघसः अघसतम् अघसत, अघसम अघसाव अघसाम। विधिलिंगी घसेत घसेताम घसेयुः, घसेः घसेतम घसेत, घसेयम घसेव घसेम। अग्रे आशीर्लिंगी अस्य प्रयोगो न भवति, यतो हि तत्र प्रयोगे किमपि लिंगम नास्ति। विधिलिंगी प्रयोगे लिंगम अस्ति। किम? द्वादौ पाठः परस्मैपदीषु पाठः, अतः घसेत इति रूपम् उक्तम्। आशीर्लिंगी प्रयोगे किमपि लिंगम नास्ति, लिंगाभावात् वचनाभावाच्च तत्र प्रयोगो न भवति। एवञ्च लकारद्वये प्रयोगो नास्ति, लिटि लकारे आशीर्लिंगी लकारे च। अन्येषु अष्टसु लकारेषु प्रयोगः अस्ति। अग्रे
लुङि लकारे प्रयोगः अस्ति, तत्र प्रमाणम् अस्ति लृदित्वात् अंग विधानम्, अंग विधायकं सूत्रम् उपस्थाप्यते पुषादि द्युताद्य लृदितः परस्मै पदेषु। अत्र सूत्रे पदद्वयं वर्तते, पुषादि द्युताद्य लृदितः इति एकं पंचम्येकवचनान्तं, परस्मै पदेषु सप्तमी बहुवचनान्तं। पुषादि द्युताद्य लृदितः इत्यत्र पुषादिश्च द्युतादिश्च लृदिच्च तेषां समाहारः इति समाहारद्वन्द्वो वर्तते। समासे कृते पुषादि द्युताद्य लृदित् इति रूपं जातं, तस्य पंचम्यक वचने रूपम् अस्ति पुषादि द्युताद्य लृदितः। द्वित्यादि इत्यत्र यः इकारः तस्य यणादेशो जातः, लृदित इति लृकार रूपे अचि परतः, अतएव द्युताद्य इति रूपम् अस्ति। अस्य सूत्रस्य अर्थः कः भवति? श्यन विकरण पुषादेः द्युतादेर् लृदितश्च परस्य च्लेः अंग स्यात् परस्मै पदेषु। प्रथमम् इदं ज्ञातव्यं यत् पुषादेः इत्यस्य स्थाने श्यन विकरण पुषादेः इति वृत्तौ किमर्थम् उक्तम्? पुषादि शब्दस्य विशेषणं दत्तम् अस्ति श्यन विकरण इति। विशेषणं भवति अन्य व्यावर्तनाय, तेन कः व्यावर्त्यते? ज्ञातव्यम्। अयं पुष धातुः भ्वादौ अपि पठितः, पूर्वमेव आगतः। पुष धातोः प्रयोगः पूर्वम् आगतः, पुष पुष्टौ पोषति। अयं पुष धातुः दिवादौ अपि पठितः अस्ति, दिवादि प्रकरणे अपि आगमिष्यति। किंच क्रियादौ अपि पठितो वर्तते, चुरादौ अपि वर्तते। चतुर्षु गणेषु अस्य पाठः अस्ति। तर्हि पुषादि शब्देन कस्य ग्रहणं? वादिगण पठितस्य पुषादेः, दिवादिगण पठितस्य पुषादेः, क्रियादिगण पठितस्य पुषादेः अथवा चुरादिगण पठितस्य पुषादेः इति विचार्यम्। अत्र यः भ्वादौ पुषादिः वर्तते तस्य तु ग्रहणं नास्ति। अत्र कथं ज्ञायते बहुवादिकस्य पुषादेर् ग्रहणं नास्ति इत्यत्र किं प्रमाणम्? यदि बहुवादिकस्य पुषादेर् ग्रहणं स्यात् तर्हि अग्रे द्युतादि शब्दस्य ग्रहणं न कर्तव्यं भवेत्। यतोहि अत्रैव अग्रे द्युत धातुः अपि आगच्छति, पुषादि ग्रहणेनैव तदन्तर्गतस्य द्युतादेः अपि ग्रहणं सिद्धं स्यात्। पुषादेः पृथक् पृथक् द्युतादेर् ग्रहणं कर्तव्यं न भवेत्। कृतम् अस्ति, तेन ज्ञायते अत्र बहुवादिकस्य पुषादेर् ग्रहणं नास्ति। तर्हि क्रियादेर् ग्रहणं स्यात्। तत्र वक्तव्यं क्रियादेरपि क्रियाद्यन्तरगणस्यापि पुषादेः ग्रहणम् अत्र नास्ति। कुतः? तत्र क्रियादौ पुष धातोः अनन्तरं चत्वारः एव धातवः सन्ति। यदि तेषां ग्रहणम् इष्टं स्यात् तर्हि ते सर्वे पुष धातु सहिताः अग्रे पठिताः ये चत्वारः धातवः सन्ति, मुष धातुः, खच धातुः, हेठ धातुः, ग्रह धातुश्च, ते सर्वे धातवः लृदितः एव कर्तव्याः स्युः लाघवात्। तेषु सर्वेषु धातुषु पुष सहितेषु पंचसु धातुषु लृदित्सु सत्सु तेभ्यः परस्य च्लेः अंगादेशः सिद्धः स्यात्। किमर्थं पृथक् पुषादि ग्रहणं करणीयम्? अतः क्रियादेः अपि ग्रहणम् अत्र नास्ति। चुरादेस्तु ग्रहणं न भवितुम् अर्हति।
कुतः तत्र मध्ये नीचा व्यवधानं भवति। धातोः अव्यवहितः परः चिलिः तत्र न प्राप्तुं शक्यते। धातोः परः प्रथमं णिच् प्रत्ययः भवति। तदनन्तरं णिजन्तस्य धातु संज्ञायां णिजन्तात् धातोः लकाराः आगच्छन्ति। अतः तत्र णिज रहितात् पुष धातोः अव्यवहितः परः चिलिः न लभ्यते। तस्मात् कारणात् तत्रापि अङ्गादेशो भवितुं नार्हति। तर्हि अवशिष्यते दिवाद्यन्तरगणः पुषादिः। अतएव स्पष्टीकरणार्थं वृत्तौ उक्तं श्यन् विकरणः यः पुषादिः। कः? दिवादिगण पठितः दिवाद्यन्तरगणः। श्यन् व्याकरण पुषादेः द्युतादेः द्युतादिः अत्रैव अग्रे आगच्छति। लृदितश्च लृत् इत् यस्य स लृदित् तस्मात् लृदितः धातोः परस्य च्लेः अङ् स्यात्। च्लेः इति पदम् अनुवर्तनीयम्। च्लेः सिच् इति सूत्रात्। अङ् इत्यपि अनुवर्तनीयम्। आस्यति वक्ति ख्याति भ्योङ् इति सूत्रात्। च्लेः अङ् इति उभे अपि पदे अनुवृत्ते स्तः। अतः अर्थो भवति च्लेः स्थाने अङ् आदेशो भवति। परस्मै पदेषु इति सूत्रे उक्तम्, न तु आत्मनेपदेषु। यदि कश्चित् धातुः आत्मनेपदी अस्ति तर्हि तस्मात् परस्य च्लेः अङ् न भवति। परस्मैपदी यो धातुः पुषादिः द्युतादिः लृदिच्च तस्मादेव परस्य च्लेः स्थाने अङ् आदेशो भवति। एवं प्रकारेण सूत्रस्य अर्थः निष्पन्नः, अवगतः। सूत्रार्थः सम्यक्तया अवगतः। दिवादिगण पठितः यः पुषादिः, पुषादिगण पठिताः धातवः। किंच द्युतादिः द्युतादिगण पठिताः ये धातवः तेभ्यः परस्य। किंच लृदितः ये धातवः तेभ्यः परस्य च्लेः स्थाने अङ् आदेशो भवति परस्मै पदे। अत्र लृदित् धातुः अस्ति घस्लृ इति। तस्मात् घस् धातुः परस्य च्लेः स्थाने सिजादेशं बाधित्वा अङ् आदेशो भवति। अङ् नकारस्य संज्ञायां लोपे अकारः अवशिष्यते। तर्हि रूपं भवति अघस् अत सम्मेलने अघसत्। यद् रूपं लङि लकारे तदेव रूपं जातं लुङि लकारे अपि। लङि शप् प्रत्ययः अस्ति, लुङि च्लेः स्थाने अङ्गादेशः अस्ति। अघसत् अघसताम् अघसन् अघसः अघसतम् अघसत अघसम् अघसाव अघसाम। लृङि यथा लृटि लकारे तद्वत् धातोः अवयवस्य सकारस्य सः स्यार्थ धातुके इति सूत्रेण तकारादेशे रूपाणि भवन्ति। अघत्स्यत् अघत्स्यताम् अघत्स्यन् अघत्स्यः अघत्स्यतम् अघत्स्यत अघत्स्यम् अघत्स्याव अघत्स्याम। अग्रे त्रयः धातवः समानेषु अर्थेषु वर्तन्ते। जर्ज चर्च झर्झ परिभाषण हिंसा तर्जनेषु। परिभाषणे अर्थे, हिंसायाम् अर्थे, तर्जने च अर्थे। तर्जनं भवति भर्त्सनं, हिंसा हिंसनं। परिभाषणं किमस्ति? सनिन्दोपालम्भः। निन्दापूर्वकं यः उपालम्भः प्रदीयते सैव क्रिया भवति परिभाषणम्। तो एतेषु अर्थेषु एते त्रयः धातवः सन्ति। त्रयाणाम् अपि धातूनां सहैव एकैकं रूपं सर्वेषु लकारेषु उच्यते। लटि जर्जति चर्चति झर्झति। लिटि जजर्ज चचर्च जझर्झ।
लुटी जर्जिता चर्चिता झर्जिता, लिटि जर्जिष्यति चर्चिष्यति झर्जिष्यति, लोटी जर्जतु चर्चतु झर्झतु, लंगी अजर्जत अचर्चत अझर्झत, विधिलिंगी जर्जेत चर्चेत झर्झेत, आशीर्लिंगी जर्ज्यात चर्च्यात झर्झ्यात, लुंगी अजर्जीत अचर्चित अझर्झित, लिंगी अजर्जिष्यात अचर्जिष्यात अझर्जिष्यात। यादृशाः अर्थाः सन्ति एतेषां धातूनां तादृशम् एव स्वरूपमपि अस्ति। झर्ज झर्ज। अग्रे पिस्री पेस्री गतौ, गत्यर्थकौ द्वौ धातु वर्तेते, द्वावपि ऋदितौ स्तः। एतयोः धातुओः रूपाणि लिटि लकारे प्रथम वचनं विहाय द्विवचने बहुवचने च भिन्नानि भविष्यन्ति, किंच आशीर्लिंगी लकारे भिन्नानि रूपाणि भविष्यन्ति, अन्यत्र तु सर्वेषु लकारेषु समानानि एव रूपाणि द्वयोः धातोः भविष्यन्ति। यतोहि पिश धातुः लघुपदः अस्ति, तस्य उपधाभूतस्य इकारस्य लघुपद गुणे कृते पेश इति रूपं जायते एव। अपरः यः धातुः पेश तत्र स्वाभाविकः एव औपदेशिकः एव एकारः वर्तते, अतः लटि रूपं समानं, पेशति पेशति द्वयोः धातोः। लिटि त्रिषु अपि पुरुषेषु एकवचने समानं रूपं भविष्यति, यतोहि एकवचने गुणो भवति, द्विवचने बहुवचने च असंयोगाल् लिट् इति कित्वात् प्रत्ययस्य तत्र गुणनिषेधो भवति, अतः गुणनिषेधात् पिश धातोः रूपाणि भिन्नानि, पेश धातोः रूपाणि भिन्नानि भवन्ति। अतः तत्र लिटि लकारे द्वयोः धातोः रूपाणि वक्तव्यानि। स्पष्टार्थम्, पिश धातोः रूपाणि पिपेस पिपिसतु पिपिसु, पिपेसिथ पिपिसथु पिपिसा, पिपेसा पिपिसिव पिपिसिम। पेश धातोः पिपेस पिपेसतु पिपेसु, पिपेसिथ पिपेसथु पिपेसा, पिपेसा पिपेसिव पिपेसिम। स्पष्टं जातं। द्विवचने बहुवचने च रूपाणि भिन्नानि। लुटि उभयोः धातवोः पेशिता, लिटि उभयोः पेशिष्यति, लोटि उभयोः पेशतु, लङि उभयोः अपेशत, विधिलिङि उभयोः पेशेत्, आशीर्लिङि भेदः। तत्र यासुटः कित्वात् पिश धातोः गुणनिषेधो भवति, अतः तस्य रूपाणि भवन्ति पिस्यात् पिस्यास्तां पिस्यासुः, पेश धातुस्तु पेस्यात् पेस्यास्तां पेस्यासुः। लुङि द्वयोरपि धातवोः अपेसित्, लृङि अपेसिष्यात्। अतएव लिटि लकारे रूप भेदः उक्तः द्वयोः धातुओः। पिपिसतुः पिश धातोः रूपमस्ति, पिपेसतुः पेश धातोः रूपमस्ति। अग्रे धातुरस्ति हसे हसने, हसे इति एदित् धातुः अस्ति, तस्य एकारस्य संज्ञा अस्ति, अतः धातुः एदित् अस्ति। एदित्वस्य फलम् अस्ति म्यन्त क्षण श्वस जागृणि श्वेदिताम् इति वृद्धि निषेधः। रूपाणि भवन्ति लटि हसति, लिटि जहास जहसतु जहसुः, जहसिथ जहसथुः जहस, जहास जहसिव जहसिम, लुटि हसिता, लिटि
हसिष्यति, हसिष्यति इत्यस्य सुन्दरः प्रयोगः अस्ति। रात्रिर्गमिष्यति भविष्यति सुप्रभातम्, भास्वानुदेष्यति हसिष्यति पंकजश्री, इत्थं विचिन्तयति कोशगते द्विरेफे, हा हन्त हन्त नलिनीं गज उज्जहार। हसिष्यति प्रयोग, पंकजश्री हसिष्यति। लोटी हसतु, लंगी अहसत, विधिलिंगी हसेत, आशीर्लिंगी हस्यात्, लुंगी अहसीत इति एकमेव रूपं भवति। अतो हलादेर लघोः इति प्राप्तायाः वृद्धेः निषेधो भवति सम्यन्त क्षण श्वस जागृनिष्वेदिताम् इति सूत्रेण, धातोः एदित्वात्, एदित्वात्। एदितः ये धातवः तेषां लघोः अकारस्य वृद्धिः न भवति। हसित लिंगी अहसिष्यत् भवतु, अत्रैव भवतु। पाठविरामः। समयः सञ्जातः। ओम शांति शांति शांति।